इदम् आदिमम् अध्ययनसत्रं वर्तते। अद्य आरभ्य दिनत्रयं यावत् पुष्कराचार्याः कक्षां स्वीकुर्वन्ति। पुष्कराचार्याः वेदविज्ञानगुरुकुले एव अध्ययनं कृतवन्तः। ततः अनन्तरं महेश्वरन् आचार्याणाम् अन्तिके वेदान्त अध्ययनं कृत्वा पाण्डिचेरी विश्वविद्यालये तेषां विद्यावारिधिं च सम्प्राप्य अधुना आदर्श संस्कृतविश्वविद्यालये ते असिस्टेण्ट् प्रोफेसर् रूपेण कार्यं कुर्वाणाः वर्तन्ते। ते अधुना सिद्धान्तबिन्दु कक्षां स्वीकुर्वन्ति। श्रीगुरुभ्यो नमः। अधिगच्छति शास्त्रार्थः स्मरति श्रद्दधाति च यत्कृपालेशतस्तस्मै नमोऽस्तु गुरवे सदा। श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। श्रीगुरुभ्यो नमः। सर्वेभ्यः उपस्थितेभ्यः मदीयाः नमस्काराः। अद्य आरभ्य मासत्रयं यावत् सिद्धान्तबिन्दुग्रन्थस्य पङ्क्तिशः अध्ययनम् अस्यां कार्यशालायां चिकीर्षितं वर्तते। तत्र भवन्तः सर्वे सोत्साहं भागं गृह्णन्तु इति मदीयम् आद्यं निवेदनम्। किञ्चिदिव सिद्धान्तबिन्दुग्रन्थस्य विषये ज्ञानम् अस्माभिः ह्यः उद्घाटनकार्यक्रमावसरे प्राप्तमेव। तथापि उपोद्घातरूपेण प्रवेशार्थं किञ्चित् उक्त्वा ग्रन्थं प्रविशामः। अहं मन्ये यत् सर्वेषां निकटे सिद्धान्तबिन्दुपुस्तकं तत् PDF वा स्यादिति। अहं तु दक्षिणामूर्तिमठप्रकाशनेन न्यायरत्नावलीसहितसिद्धान्तबिन्दुपुस्तकं यत् मुद्रितं वर्तते तत् पुस्तकम् उपजीव्य पङ्क्तिसमन्वयं कर्तुं प्रयासं करोमि। अन्यानि अपि सिद्धान्तबिन्दुपुस्तकानि सन्ति। भवन्तः यथा सौकर्यं पुस्तकं स्वीकृत्य पङ्क्तिसमन्वये भागं गृह्णन्तु। सिद्धान्तबिन्दुः इत्येकः प्रकरणग्रन्थः। प्रकरणं नाम किम् इति साम्प्रदायिकाः वदन्ति। शास्त्रैकदेशसम्बद्धं शास्त्रकार्यान्तरे स्थितम् आहुः प्रकरणं नाम ग्रन्थभेदं विपश्चितः इति। शास्त्रस्य कश्चिदेकदेशः प्रधानो विषयः यस्मिन् ग्रन्थे निरूप्यते। शास्त्रेण यत् कार्यं कर्तव्यं तदपेक्षया विलक्षणं कार्यं च येन ग्रन्थेन सम्पाद्यते तादृशः ग्रन्थः प्रकरणग्रन्थः इत्युच्यते। अस्मिन् सिद्धान्तबिन्दुनामके ग्रन्थे अपि यद्यपि वेदान्तशास्त्रस्य बहवः विषयाः निरूपिताः सन्ति तथापि क्वचित् प्रसङ्गागताः उपासनादिविचाराः परित्यक्ताः इति कृत्वा शास्त्रेण यच्च यावच्च बोध्यते तत्सर्वम् अनेनापि ग्रन्थेन बोध्यते इति न मन्तव्यम्।
प्रधानास्तु विषयाः इह निरूप्यन्ते। अतः शास्त्रैकदेशविषयकं ग्रन्थरत्नम् इदं वर्तते। किम् अस्य प्रयोजनम् इति मङ्गलश्लोकव्याख्यानावसरे अस्माभिः ज्ञातव्यम्। अस्य ग्रन्थस्य रचयितारः वर्तन्ते मधुसूदनसरस्वती श्रीचरणाः। यद्यप्ययं स्वतन्त्रग्रन्थत्वेनापि प्रणेतुं शक्येत, तथापि मधुसूदनसरस्वती श्रीचरणैः अयं ग्रन्थः दशश्लोकी व्याख्यानरूपेण उपनिबद्धो वर्तते। इदमस्माभिः ज्ञातव्यम्। दशश्लोकी इति भगवत्पादैः निदिध्यासनार्थं प्रणीतः कश्चित् पद्यात्मकः स्वल्पग्रन्थो वर्तते। सामान्यतः तं ग्रन्थं पश्यामः चेत् कश्चित् प्रसन्नः अर्थः स्फुटम् अवगम्यते। तथापि तस्य स्तोत्रस्य गाम्भीर्यं ज्ञापयितुं सिद्धान्तबिन्दुरूपा व्याख्या श्रीचरणैः प्रणीता वर्तते। इदं ज्ञातव्यं मया पूर्वमप्युक्तं, यद्यपि अयं स्वतन्त्रः ग्रन्थः भवितुम् अर्हति स्म, तथापि आचार्यकृतिनिवेशनं श्रीचरणैः कृतं। तच्च कुतः इत्युक्ते प्राचीनसम्प्रदायस्तथा वर्तते। भामतीकारैरपि मङ्गलश्लोके इत्थमेव निरूपितम्। आचार्यकृतिनिवेशनमपि आचार्यकृतिनिवेशनम् अस्मदीयम् अवधूतम् अपि वचः पवित्रयति। तर्हि स्वकीयस्य ग्रन्थस्य उपादेयत्वं भवतु इत्येतदर्थं दशश्लोकी ग्रन्थस्य गभीरार्थः स्फुटम् अवगम्यताम् इत्येतदर्थं च दशश्लोकी व्याख्यारूपेण सिद्धान्तबिन्दुः इति ग्रन्थः मधुसूदनसरस्वती स्वामिपादैः विरचितो वर्तते। तेषां विषये न अधिकं वक्तव्यम्, यतो हि अद्वैतसिद्धिं रचयित्वा इमे दार्शनिके जगति अत्यन्तं विश्रुताः वर्तन्त एव। तेषां विषये वृद्धाः वदन्ति मधुसूदनसरस्वत्याः पारं वेत्ति सरस्वती, वेत्ति पारं सरस्वत्याः मधुसूदनसरस्वती इति। ब्रह्मानन्दस्वामिपादैः अद्वैतसिद्धेः सिद्धान्तबिन्दोश्च काचित् विलक्षणा व्याख्या रचिता वर्तते। तत्र तैः मधुसूदनसरस्वती श्रीचरणानां प्राशस्त्यम् अनेन श्लोकेन ज्ञापितं वर्तते। तर्हि तादृशैः श्रीचरणैः अयं ग्रन्थः रचितः इत्येतदेव अस्य ग्रन्थस्य उपादेयत्वं ज्ञापयति इति अहं मन्ये। इतः परं मङ्गलं पठामः। समीचीनः एकः श्लोको वर्तते। श्रीशङ्कराचार्य नवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्रश्रवणालसानां बोधाय कुर्वे कमपि प्रयत्नम्। क्वचित् पाठभेदोऽप्यस्ति। बोधाय कुर्वे कमपि प्रबन्धम् इत्यपि पाठः अस्ति। वेदान्तशास्त्रश्रवणालसानां बोधाय अहं
कमपि विलक्षणं प्रबन्धं कमपि अनिर्वचनीयं प्रयत्नं कुर्वे इति योजना। किं कृत्वा श्रीशंकराचार्य नवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य अहम् एतादृशं प्रबन्धं कुर्वे इति। अत्र प्रथमपङ्क्तौ तावत् श्लेषो वर्तते, अर्थद्वयस्य प्रतीतिः विवक्षिता अस्ति। विश्वेश्वरं प्रणम्य इति वर्तते। विश्वेश्वर सरस्वती इति नामानः यतिवर्याः मधुसूदन स्वामिनां दीक्षा गुरवः आसन् इति अस्माभिः ज्ञायते। मधुसूदन सरस्वती स्वामिनाम् अन्ये ग्रन्थाः यदि अवलोकिताः सन्ति तर्हि इदम् अस्माभिः ज्ञातुं शक्यते यत् विश्वेश्वर सरस्वती इति तेषां दीक्षागुरूणां नाम वर्तते। तर्हि स्वगुरुप्रणामः इह विवक्षितः इत्येकः अर्थः। अपरस्तु अर्थः काशी विश्वेश्वरस्य नमस्कारोऽपि अत्र चिकीर्षितो वर्तते। पश्यन्तु, यस्य देवे पराभक्तिः यथा देवे तथा गुरौ इति श्रुत्युक्तरीत्या भगवतः अपि नमस्कारः क्रियते, स्वगुरोरपि नमस्कारः क्रियते। इयं प्रसिद्धिरस्ति यत् मधुसूदन सरस्वती स्वामिनः यद्यपि वंगदेशीयाः तथापि काश्यां श्री विश्वेश्वर सरस्वती श्रीचरणानाम् अनुग्रहात् लब्ध चतुर्थ आश्रमाः सन्तः श्री गोपाल मठे स्थित्वा श्री माधव सरस्वतीनाम् अनुग्रहात् वेदांत शास्त्रं तत्र पाण्डित्यञ्च अवाप्तवन्तः इति। तथा च काश्यां शास्त्रम् अधीतं, काश्यां वेदांत ग्रन्थाः एतैः रचिताः, तथा च एतेषां काशी विश्वनाथे महती भक्तिः आसीत् इति उन्नेतुं शक्यते। तथा च अस्मिन् श्लोके ग्रन्थकर्तारः काशी विश्वनाथस्यापि नमस्कारं कुर्वन्ति, स्वगुरोः अपि नमस्कारं कुर्वन्ति। अतः विश्वेश्वरं विश्वगुरुं प्रणम्य इति तैरुक्तं। विश्वेश्वरपदेन यदा काशी विश्वनाथः ग्राह्यः तदानीं श्रीशंकराचार्य नवावतारम् इत्यस्य अन्यादृशः अर्थः वर्णनीयः। यदा तु विश्वेश्वरपदेन स्वगुरूणां बोधनम् इष्टं तदानीं प्रकारान्तरेण प्रथमे पदे समासः आश्रयणीयः इति रीतिः साम्प्रदायिकानां वर्तते। पश्यन्तु, श्रीशंकराचार्यः नवावतारः यस्य परमेश्वरस्य काशी विश्वनाथस्य सः काशी विश्वनाथः श्रीशंकराचार्य नवावतारः। तं श्रीशंकराचार्य नवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य इति तदानीम् अर्थः अवगन्तव्यः। यदि तु विश्वेश्वरपदेन स्वगुरोः अभिधानं चिकीर्षितं तदानीं श्रीशंकराचार्यस्य नवावताररूपेण वर्तमानं विश्वेश्वरं प्रणम्य इत्युक्ते विश्वेश्वर सरस्वती स्वामिपादाः श्रीशंकराचार्याणामेव अभिनव अवताररूपेण वर्तन्ते इति तदानीम् अर्थः ग्राह्यः। यदा काशी विश्वनाथः विवक्षितः तर्हि श्रीशंकराचार्यः नवावतारः यस्य इति बहुव्रीहिः आश्रयणीयः। यदि तु स्वगुरूणाम् अभिधानं विवक्षितं
तर्हि श्रीशङ्कराचार्यस्य नवावताररूपेण वर्तमानाः विश्वेश्वरसरस्वती स्वामिपादाः विवक्षिताः भवन्ति। तर्हि अर्थद्वयम् अपि अत्र विवक्षितं वर्तते इति व्याख्यातारः वदन्ति। श्रीशङ्कराचार्यनवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्रश्रवणालसानां बोधाय कुर्वे कमपि प्रयत्नम् इत्यस्ति। वेदान्तशास्त्रश्रवणालसानाम् इत्यस्य अर्थः ज्ञातव्यः। सामान्यतः किं प्रतीयते? वेदान्तशास्त्रं श्रोतुं येषाम् आलस्यं वर्तते तेषां कृते अयं ग्रन्थः रचितः वर्तते इति। शास्त्रं तु महद्वर्तते, तत् श्रोतुं शक्तिर्नास्ति, अतः अल्पकायं कञ्चित् ग्रन्थं पठितुम् इच्छन्ति बहवः विद्यार्थिनः, तान् उद्दिश्य अयं ग्रन्थः प्रणीतः इति सामान्यतः अर्थः वक्तुं शक्यते। तत्र वेदान्तशास्त्रं किम् इति आदौ ज्ञातव्यम्। वेदान्तो नाम उपनिषत् इति तु ज्ञायते एव। वेदान्तशास्त्रं किम् इत्युक्ते टीकाकाराः वदन्ति, अहं तत्रत्यां पङ्क्तिमेव उद्धरामि, शारीरकमीमांसारूपचतुरध्यायी तद्भाष्य तदीयटीकावाचस्पत्य तदीयटीकाकल्पतरु तदीयटीका परिमलरूपग्रन्थपञ्चकम् इत्यर्थः। वेदान्तशास्त्रं नाम ग्रन्थपञ्चकम्। के ग्रन्थास्तत्र अन्तर्भवन्ति? भगवता बादरायणेन रचिता शारीरकमीमांसा। तस्याः शारीरकमीमांसायाः ब्रह्मसूत्र अपरनामधेयायाः भाष्यं प्रणीतं भगवत्पादैः। भाष्यस्य व्याख्यानं वाचस्पतिमिश्रैः प्रणीतं भामतीसंज्ञकम्। भामत्याः व्याख्यानं वर्तते अमलानन्दस्वामिपादैः विरचितं कल्पतरुसंज्ञकम्। कल्पतरोर्व्याख्यानं वर्तते श्रीमदप्पय्यदीक्षितेन्द्रैः विरचितं परिमलाख्यम्। एते पञ्चग्रन्थाः मिलित्वा वेदान्तशास्त्रपदेन स्वीकर्तव्याः इति टीकाकृतां ब्रह्मानन्दस्वामिनाम् अभिप्रायः। शारीरकमीमांसारूपचतुरध्यायी तद्भाष्य तदीयटीका वाचस्पत्य तदीयटीका कल्पतरु तदीयटीका परिमलरूपग्रन्थपञ्चकम् वेदान्तशास्त्रपदेन स्वीकर्तव्यम्। तर्हि एतादृशस्य महतः वेदान्तशास्त्रस्य श्रवणे आलस्यं स्वाभाविकम्। तर्हि शास्त्रं पठितुम् आलस्यमस्ति चेत् ग्रन्थमिमं पठन्तु इत्यभिप्रायो वा इत्युक्ते अत्रापि टीकाकाराणाम् अन्यादृशः पन्थाः वर्तते। श्रवणालसानाम् इत्यस्य यद्यपि संक्षेपेण सारं श्रोतुकामानाम् इत्यर्थः व्याख्यातुं शक्यते, तथापि ब्रह्मानन्दस्वामिपादाः वदन्ति तत् शास्त्रे श्रुतेपि यत् संदिग्धं तत् अनेन प्रकरणेन निश्चेतुं शक्यते इति। समग्रं शास्त्रं पठित्वापि संदिग्धाः विषयाः केचन अवशिष्यन्ते, तेषामपि निर्णयः एतद्ग्रन्थपठनेन भविष्यति इति। सामान्यतः कः अर्थः? श्रवणालसानाम् एतच्छास्त्रश्रवणालसानां संक्षिप्तसाररूपेण शास्त्रार्थं बोधयितुम् अयं ग्रन्थः प्रणीतः इति। किन्तु व्याख्यातृभिः कथम् अस्य अर्थः स्वीकृतः? तच्छास्त्रं पठित्वापि यत् संदिग्धम् अवशिष्यते
तस्य सन्देहस्य निवारणार्थम् अयं ग्रन्थः रचितः इति। संक्षेपेण रचितः इति तु स्पष्टमेव। अत्र कीदृशः संक्षेपः विवक्षितः इत्युक्ते पूर्वोक्तरीत्या प्रासंगिक उपासनादि विचारं परित्यज्य यत् परमतात्पर्य विषयीभूतम् आत्मतत्त्वं तदेव इह प्राधान्येन निरूपितम्। प्रासंगिकाः सर्वेपि विचाराः परित्यक्ताः, अतः ग्रन्थस्य शरीरतो लाघवं वर्तते। वेदान्तशास्त्रश्रवणालसानां बोधाय पूर्वे कमपि प्रबन्धम्। अयमपि एकः प्रयोगः अस्माभिः ज्ञातव्यः। आलङ्कारिकाः अस्मिन् विषये अत्यन्तं प्रामाणिकतया व्याख्यानं कुर्वन्ति। यदा कमपि प्रबन्धं करोमि इति कश्चित् वदेत्, तदानीं तस्य कोऽर्थः इत्युक्ते अभिनवः, अनिर्वचनीयः, विलक्षणः, चमत्कारप्रदायकः कश्चिदंशः तत्र विवक्षितः इति। इति अर्थः वर्तते। कमपि प्रबन्धं करोमि इत्युक्ते विलक्षणमेकम् अनिर्वचनीयं ग्रन्थम् एतावत्पर्यन्तम् ईदृशः पन्थाः न केनापि आश्रितो वर्तते, तादृशं कमपि प्रबन्धम् अहं करोमि इत्याशयः। तथा च अहं चिन्तयामि एतावता मङ्गलश्लोकस्य अर्थः स्पष्टः स्यादिति। श्रीशङ्कराचार्यनवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्रश्रवणालसानां बोधाय कुर्वे कमपि प्रयत्नम् इति। इतः परं साक्षात् ग्रन्थारम्भः, ग्रन्थादौ प्रतिज्ञा वर्तते काचित्। इह खलु साक्षात् परम्परया वा सर्वान् जीवान् समुद्दिधीर्षुः भगवान् श्रीशङ्करः अनात्मभ्यो विवेकेन आत्मानं नित्यशुद्धबुद्धमुक्तस्वभावं संक्षेपेण बोधयितुं दशश्लोकीं प्रणिनाय। भगवान् शङ्करः दशश्लोकीं प्रणिनाय इति योजना। किमर्थं प्रणिनाय? अनात्मभ्यः विवेकेन आत्मानं संक्षेपेण बोधयितुं प्रणिनाय। के अत्र अधिकारिणः? सर्वेपि जीवाः। कथं सर्वेषां जीवानाम् अधिकारः? केषाञ्चित् साक्षात् अधिकारः, केषाञ्चित् परम्परया अधिकारः। सर्वान् जीवान् समुद्दिधीर्षुः भगवान् इत्युक्तम्। तथा च कीटादीनामपि कदाचित् मनुष्यादिभावं प्राप्य अस्मिन् शास्त्रे अधिकारः सिद्ध्यति इति विवक्षितं वर्तते। अनेन च प्रतिपक्षिणाम् एकं मतं निराकृतं वेदितव्यम्। कैश्चिदर्वाचीनैः नित्यनारकीयाः इति केचन जीवाः अङ्गीकृताः वर्तन्ते। तेषां नित्यं नरके वासं कुर्वतां तेषां कदापि उद्धारो न भविष्यति इति तेषाम् अभिनिवेशो वर्तते। किन्तु अद्वैतिनां तथा अभिप्रायो नास्ति। अपि चेत् सुदुराचारः भजते माम् अनन्यभाक् साधुरेव स मन्तव्यः इत्यादि रीत्या, भगवतोक्तरीत्या सर्वेषामपि क्रमेण शास्त्रे अधिकारः आयाति। तेषां सर्वेषामपि उद्धारः, उद्धारो नाम दुःखस्य अत्यन्तनिवृत्तिः भविष्यति। तर्हि तत् प्रयोजनं मनसि निधाय सर्वान् जीवान् समुद्दिधीर्षुः भगवान् श्रीशङ्करः दशश्लोकीं प्रणिनाय। दशश्लोकी नामकस्य
अल्पकायस्य प्रकरणस्य रचनं कृतवान् भगवान् श्रीशङ्करः। तत्र अनात्मभ्यः विवेकेन आत्मानं बोधयितुम् अनेन दुःखस्य कारणं सूचितं भवति। आत्मतत्त्वज्ञानं यतो नास्ति अतः दुःखम्। आत्मानात्मनोः विवेको न जातः, विवेको न गृहीतः, अतो दुःखम्। यदा तु आत्मानात्मनोः विवेकज्ञानं भविष्यति तदानीम् अनात्मनः मिथ्यात्वम् अवगत्य आत्मनः नित्यशुद्धबुद्धमुक्तस्वभावत्वञ्च अवगत्य कृतकृत्यो भवति। अज्ञानस्य स्वसंस्कारेण सह नाशो भविष्यति, मुक्तो भविष्यति इत्यादि अभिप्रायो वर्तते। तदर्थं जीवानां दुःखं कुतः? आत्मानात्मनोरविवेकः वर्तते इति कृत्वा। तर्हि आत्मा बोधनीयः, किन्तु आत्मा कया विधया बोधनीयः? आत्मानं सर्वेपि जानन्ति, किन्तु अनात्मव्यतिरिक्तत्वेन न जानन्ति इति क्लेशः। तर्हि अनात्मभ्यः विवेकेन आत्मानं बोधयितुम्। स च विविक्तः आत्मा कीदृशो वर्तते इत्युक्ते नित्यशुद्धबुद्धमुक्तस्वभावो वर्तते। इदं भाष्येषु असकृत् पठितं पदं नित्यशुद्धबुद्धमुक्तस्वभावम् इति। तत्र नित्यत्वं नाम काल अपरिच्छिन्नत्वं, शुद्धत्वं च रागद्वेषादिरहितत्वं, बुद्धत्वं नाम स्वप्रकाशत्वं, मुक्तत्वं च अविद्यारूपबन्धशून्यत्वम् इति इमेऽपि अंशाः प्रायः यैः प्रस्थानत्रयभाष्यम् अधीतं पठ्यते वा तेषाम् इदं सर्वं परिचितं वर्तते। तर्हि तादृशम् आत्मानं बोधयितुम् एव दशश्लोकी ग्रन्थस्य प्रणयनं कृतं भगवत्पादैः इति जातम्। इतः परम् अत्र पूर्वपक्षः, पूर्वपक्षस्य रीतिः अपि प्रायः बहुभिः ज्ञायते एव। कदापि कस्यचित् नूतनस्य ग्रन्थस्य वा शास्त्रस्य वा आरम्भो भवति तदानीम् आदौ एकः पूर्वपक्षः इदं शास्त्रं वा अयं ग्रन्थो वा न आरम्भणीयः इति। शास्त्रस्य अनारम्भणीयत्वं पूर्वपक्षिणा स्थाप्यते, प्रयोजनमस्ति इति कृत्वा इदं शास्त्रम् आरम्भणीयम् इति सिद्धान्तिना व्यवस्थापनीयम्। इयं रीतिः प्रायः सर्वेषु शास्त्रेषु वर्तते। तामेव रीतिम् अनुसृत्य अत्र कश्चित् पूर्वपक्षः कृतः वर्तते। किमेतावता उक्तं? सर्वेषां जीवानाम् उद्धारार्थं दशश्लोकी ग्रन्थस्य प्रणयनं कृतम् इति उक्तम्। तदपि कथमित्युक्ते आत्मबोधनेन। अनात्मव्यतिरिक्त आत्मानं बोधयित्वा सर्वेपि जीवाः उद्धृताः भवन्ति इति भगवत्पादानाम् अभिप्रायः। तर्हि किं फलितम् अस्ति? इदानीम् आत्मज्ञानं नास्ति, एतच्छास्त्राध्ययनेन तद् भविष्यति, तदानीमेव कृतकृत्यता, इदानीं तु बद्धता इति प्रतीयते। आत्मज्ञानेन मोक्षो भवति इति प्रतीयते। तत्र पूर्वपक्षो वर्तते, इदं शास्त्रं नारम्भणीयम्। कुतो नारम्भणीयम्? विषयाभावात् प्रयोजनाभावाच्च इति प्रसिद्धं हेतुद्वयम्। कुतः इदं शास्त्रं नारम्भणीयम्? अस्य शास्त्रस्य विषयो नास्ति, अस्य शास्त्रस्य प्रयोजनमपि नास्ति। विषयो नास्ति इति कथयितुः कः अभिप्रायः? अस्य शास्त्रस्य विषयः अस्ति किल इत्युक्ते तथा न। अस्माभिः इदं ज्ञातव्यं यत् शास्त्रं तदैव अर्थवत् भवति यदा अज्ञातं ज्ञापयति। शास्त्रस्य तदैव प्रामाण्यं वक्तुं शक्यते यदि तेन शास्त्रेण अज्ञातं किञ्चित् ज्ञाप्यते।
पश्यन्तु भवद्भिः प्रमालक्षणम् अधिगतं स्यात् अनधिगत अबाधितार्थ विषयक ज्ञानं प्रमा। प्रमायाः यो विषयः सः अनधिगतो भवेत् अबाधितश्च भवेत्। यदि अधिगतम् एव अंशं विषयीकरोति किञ्चित् शास्त्रं तर्हि तस्य शास्त्रस्य प्रामाण्यं न स्यात्, प्रमाजनकत्वं न स्यात्। यतो हि प्रमा नाम अनधिगतार्थविषयकज्ञानं। तर्हि प्रमाकरणेन कीदृशेन भवितव्यम्? अनधिगत अबाधित अर्थ विषयक ज्ञान जनकेन भवितव्यम्। यदि तेन शास्त्रेण अनधिगतः कोऽप्यंशः न बोध्यते, सर्वोऽपि अंशः यः बोध्यते सः पूर्वं प्रकारान्तरेण ज्ञातः एव, तर्हि तत् शास्त्रं कीदृशं स्यात्? ज्ञातज्ञापकं स्यात्। अज्ञातज्ञापकं भवेत्। शास्त्रस्य प्रामाण्यं भवेत् चेत् शास्त्रस्य अज्ञातज्ञापकत्वम् अपेक्षितम्। किन्तु प्रकृते अस्माकं वेदान्तशास्त्रं किं करोति? आत्मानं बोधयति। कथं बोधयति? अनात्मभ्यः विवेकेन आत्मानं बोधयति। तर्हि तादृशम् आत्मज्ञानम् अनेन वेदान्तशास्त्रेण उत्पादनीयम्। किन्तु पूर्वपक्षी वदति एतादृशम् आत्मज्ञानम् अस्माकं शास्त्रपठनात् प्रागेव अस्ति। किम् इदम् आत्मा अस्ति न वा इति शास्त्रेण बोधनीयं वा? शरीरम् आत्मा न इति किं शास्त्रेण बोधनीयं वा? इदं तु अस्माभिः ज्ञातमेव वर्तते। पश्यन्तु, शरीरं व्यावर्त्यते, आत्मा तु अनुवर्तते। इदमस्माभिः अनुमानादिप्रमाणेन अवगन्तुं शक्यते। यः अहं बाल्ये पितरौ अन्वभूवं स एव अहम् इदानीं वृद्धावस्थायां प्रणप्तॄन् अनुभवामि इति अस्माकं प्रत्यभिज्ञा वर्तते। तत्र अहङ्कारास्पदः आत्मा यः पूर्वं प्रतीयते स्म सः अधुनापि प्रतीयते। किं तर्हि कस्य परिवर्तनं जातं? शरीरं विलक्षणं जातं। बाल्यावस्थायां शरीरम् अन्यादृशम् आसीत्, इदानीं वृद्धावस्थायाम् अन्यादृशम् एव शरीरं वर्तते। तर्हि शरीरम् अन्यद् वर्तते, आत्मा अन्यः वर्तते इति ज्ञातुं शक्यते अस्माभिः। तत्र लौकिकः कश्चित् नियमः, व्यावर्त्यमानेषु अनुवर्तमानं यत् तत् तेभ्यो भिद्यते। प्रकृतेऽपि व्यावर्त्यमानेषु शरीरेषु आत्मतत्त्वं न भिद्यते इति कृत्वा आत्मतत्त्वं शरीरादिभ्यः भिन्नम् इति वयं लौकिकप्रमाणेन अवगन्तुं शक्नुमः। किं कोऽपि आत्मानं शरीरमिति मन्यते, अहं शरीरम् इति व्यवहारः अस्ति वा? नास्ति, मम शरीरमित्येव व्यवहारः अस्ति। तर्हि शरीरम् अन्यत्, आत्मा अन्यः। शरीरं तु शरीरादिकं तु इदङ्कारास्पदं वर्तते। इदङ्कारास्पदम् इत्युक्ते इदम् इत्याकारकधीविषयः वर्तते शरीरम्। आत्मा तु अहम् इत्याकारकधीविषयः वर्तते। तर्हि शरीरं न आत्मा इदङ्कारास्पदत्वात् इति अनुमानं कर्तुं शक्यते। अथवा आत्मा न शरीरम् अहङ्कारास्पदत्वात् इति अनुमानं कर्तुं शक्यते। तथा च अनुमानप्रमाणेन एव शरीरम् आत्मभिन्नम्, आत्मा वा शरीरभिन्नः इत्यवगन्तुं शक्यते। अवगन्तुं शक्यते इति न, सर्वोऽपि लोकः इदं जानात्येव। तदेव पुनः शास्त्रेण बोध्यते चेत् शास्त्रेण ज्ञातम् एव ज्ञाप्यते। ज्ञातज्ञापकं शास्त्रं भवति। तस्मिन् शास्त्रे ज्ञातज्ञापकत्वम् आयाति। अज्ञातज्ञापकत्वम् अपेक्षितं प्रामाण्यसंरक्षणार्थं। शास्त्रं यदि प्रमाणं तर्हि अज्ञातं बोधयेत्। किन्तु प्रकृते वेदान्तशास्त्रेण किं बोध्यते? शरीरव्यतिरिक्तः आत्मा बोध्यते इति यदि तव सिद्धान्तः, तर्हि अयं तु अंशः अस्माभिः प्रकारान्तरेण एव ज्ञातो वर्तते। शास्त्रेण किम् अज्ञातं बोध्यते? तर्हि इदं शास्त्रं ज्ञातज्ञापकं भवेत् इति एकम्। किञ्च यदि शरीरव्यतिरिक्त आत्मज्ञानेन मोक्षो भवति इति तव अभिमतं, तर्हि इदानीं कुतो न मोक्षः? पूर्वोक्तप्रकारेण शरीरव्यतिरिक्त आत्मज्ञानम् अस्माकम् अधुनापि वर्तते एव, तथापि दुःखम् अनुभवामः।
शरीरम् आत्मा न इति ज्ञात्वापि यदि दुःखम् अनुभूयते तर्हि एतत् शास्त्रं पठित्वापि ईदृशमेव ज्ञानं जननीयं वर्तते। अनात्मभ्यः व्यतिरेकेण आत्मा बोध्यते अनेन शास्त्रेण। तथा तदा तर्हि तादृश आत्मज्ञानेनापि मोक्षो न भवति। इदानीमेव शरीरव्यतिरिक्तम् आत्मानं ज्ञात्वापि यदि दुःखम् अनुभवति तर्हि शास्त्रेण अपि तदेव ज्ञाप्यते। तर्हि ज्ञातज्ञापकत्वं वर्तते, निष्प्रयोजनत्वं वर्तते। तर्हि किमर्थमिदं शास्त्रम् आरम्भणीयम्? शास्त्रस्य विषयः अज्ञातो भवेत्, तदानीमेव शास्त्रम् अर्थवत्। शास्त्रस्य केनचित् प्रयोजनेनापि भवितव्यम्, तदानीम् एव शास्त्रम् आरब्धुं शक्यते। शास्त्रस्य विषयः अपेक्षितः, शास्त्रस्य प्रयोजनम् अपेक्षितम्। प्रकृते तु शास्त्रस्य विषयोऽपि नास्ति, शास्त्रस्य प्रयोजनमपि नास्ति इति पूर्वपक्षो वर्तते। अहं प्रायः विस्तरेण पूर्वपक्षं निरूपितवान्। इदानीं ग्रन्थतः सः अर्थः अस्माभिः प्राप्तव्यो वर्तते। पश्यन्तु, ननु इदङ्कारास्पदेभ्यः अनात्मभ्यः विवेकेन अहङ्कारास्पदम् आत्मानं सर्वो लोकः अहमस्मि इति प्रत्येति दुःखञ्च अनुभवति। कानिचित् पदानि अत्र सन्ति, तेषाम् अर्थः मया उक्तः, पुनरपि वदामि। इदङ्कारास्पदः अनात्मा, अहङ्कारास्पदः आत्मा इति प्रयोगः इतः परं बहुवारं क्रियते। तस्य कः अर्थः? इदम् इत्याकारकप्रतीतिविषयः यो यः सः आत्मा न, किन्तु आत्मभिन्नः अनात्मा इति यावत्। अहम् इत्याकारकप्रतीतिविषयो यः स एव आत्मा। तर्हि इदङ्कारास्पदेभ्यः अनात्मभ्यः विवेकेन भेदेन अहङ्कारास्पदम् आत्मानं सर्वोऽपि लोकः जानाति, सर्वोऽपि जनः जानाति। कथं जानाति? अहम् अस्मि, अहं शरीरं न, शरीरमन्यत्, अहं शरीरविलक्षणः अस्मि इति सर्वोऽपि लोकः अहमस्मि इति प्रत्येति दुःखं च अनुभवति। अस्तु, तेन किं? तेन ज्ञातज्ञापकत्वात् निष्प्रयोजनत्वाच्च आत्मतत्त्वप्रतिपादनं व्यर्थम्। कदा आत्मतत्त्वप्रतिपादनं यत् अनेन ग्रन्थेन क्रियते तत् कदा सार्थकं स्यात्? अज्ञातं ज्ञापयति चेत्, किञ्चित् प्रयोजनवन्तमर्थं बोधयति चेत् एव अस्य शास्त्रस्य सार्थक्यं स्यात्। किन्तु उक्तरीत्या अनात्मव्यतिरिक्त आत्मज्ञानं सर्वस्यापि जन्तोः वर्तते, दुःखं च तस्य अनुवर्तते इति कृत्वा अस्य शास्त्रस्य विषयः अज्ञातो नास्ति, अस्य शास्त्रस्य प्रयोजनं च नास्ति। पश्यन्तु, तेन ज्ञातज्ञापकत्वात् निष्प्रयोजनत्वाच्च आत्मतत्त्वप्रतिपादनं व्यर्थम् इति चेन्न। एतावत्पर्यन्तं पूर्वपक्षः समाना रीतिः बहुषु ग्रन्थेषु वर्तते। भामत्यादिष्वपि पूर्वपक्षस्य रीतिः इयमेव वर्तते। इतः परं सिद्धान्तः वक्तव्यः। सिद्धान्तः सरलो वर्तते। तदर्थम् आदौ एकम् उदाहरणं, प्रसिद्धम् उदाहरणम् एव वदामि। यस्य पुरुषस्य पुक्तिकायाम् इदं रजतम् इति भ्रमः जातः वर्तते, तं पुरुषम् अहं पृच्छामि, शुक्तिः रजतं वा इति। भ्रान्तं पुरुषम् उद्दिश्य मम अयं प्रश्नः, शुक्तिः रजतं वा इति। सः वदति, शुक्तिः रजतं न। शुक्तिरजतयोः परस्परं भेदः भवता ज्ञायते वा इति पृच्छामि। सः वदति, अवश्यं मया ज्ञायते। शुक्तिः अन्या, रजतम् अन्यत्, तयोः भेदः मया सम्यक् ज्ञायते इति कः वदति? शुक्तिकायाम् इदं रजतम् इति भ्रमः यस्य जातः सः पुरुषः वदति। एवं सः वदति, तं प्रति पुनः पृच्छामि, इदं किम्? इदं तु रजतम् इति वदिष्यति। कुतः? शुक्तिरजतयोः भेदं जानन्नपि सः इदं रजतमिति कुतो वदति इत्युक्ते तत्र कारणं सरलं वर्तते।
इदं रजतम् इति ज्ञानस्य विरोधि ज्ञानं कीदृशम् इति आलोचनीयम्। इदं रजतम् इति ज्ञानस्य विरोधि ज्ञानं शुक्तिः रजतं न भवति इति ज्ञानं न। शुक्तिः रजतं न भवति इति ज्ञातवतः पुरुषस्यापि इदं रजतम् इति भ्रमो भवति। तत्र किं कारणं? यतोहि शुक्तिः रजतं न इति ज्ञानम् इदं रजतम् इति भ्रमस्य विरोधी न वर्तते। इदं रजतम् इति ज्ञानस्य विरोधि ज्ञानं कीदृशम्? इदं न रजतम् इत्येव ज्ञानम् अपेक्षितम्। इदमि रजतं तेन गृह्यते। इदमि तादात्म्येन रजतं यः गृह्णाति तस्य यदि बाधकज्ञानं किञ्चित् भवेत् तर्हि शुक्तिः रजतं न इति ज्ञानेन किं कर्तुं शक्यते? तत्र सः जानाति शुक्तिः अन्या रजतम् अन्यत् इति ज्ञात्वापि तस्य इदं रजतम् इत्येव भ्रमः अनुवर्तते। तत् कुतः? किं तत्र कारणम्? इदं रजतम् इति ज्ञानस्य विरोधि ज्ञानम् इदं रजतं न इति ज्ञानं तत् तस्य यदि अस्ति तर्हि तस्य भ्रमो निवर्तते। तद्वत् प्रकृतेऽपि लक्षणमन्यत। पश्यन्तु, शुक्तिकायाः लक्षणमन्यत, रजतस्य लक्षणमन्यत। सः लक्षणं जानाति, लक्षणदृष्ट्या भेदं जानाति चेदपि प्रतिभासतः भेदः तेन न गृहीतः वर्तते। तस्य अनुभवः कीदृशः इति परिशील्यताम्। शुक्तिकायाः लक्षणं जानाति, रजतस्य लक्षणं जानाति, तयोः भेदं जानाति, तथापि प्रतिभासः कीदृशः? इदं रजतम् इति प्रतिभासः। तद्वत् प्रकृतेऽपि अनात्मनः लक्षणं मया ज्ञायते, आत्मनः लक्षणं मया ज्ञायते, किन्तु लक्षणं ज्ञात्वा किं प्रयोजनम्? प्रतिभासतः अभेदः एव प्रतीयते, प्रतिभासतः अभेदः एव अवगाह्यते। पश्यन्तु, तदेव अत्र उक्तं, चिद्भास्यत्वेन लक्षणेन इदङ्कारास्पदानामपि देहेन्द्रियमनसां प्रतिभासतः अहङ्कारास्पदत्वेन तदविवेकात् तेन च शुद्धेत्यात्मनि दुःखित्वाद्यभिमानात् शास्त्रीयेण च ब्रह्मात्मैक्यज्ञानेन समूलस्य तस्य निवृत्तेः इति। तत्र पश्यन्तु, संक्षेपेण अत्र निरूपणं क्रियते। अनात्मनः लक्षणं किं? चिद्भास्यत्वम्। आत्मनः लक्षणं किं? चित्त्वम्। चिद्भास्यत्वं नाम दृश्यत्वं, चिति अध्यस्तत्वं, चिताभास्यत्वं, चिद्भास्यत्वं, दृश्यत्वम् इति यावत्। आत्मनः लक्षणं किं? सच्चिदानन्दरूपत्वं, चित्त्वम्। चिद्भास्याः ये पदार्थाः घटपटादयः देहेन्द्रियमनांसि च ते सर्वेपि अनात्मकोटौ अन्तर्भवन्ति। इदङ्कारास्पदत्वं तेषां वर्तते, इदम् इत्याकारकप्रतीतिविषयत्वं तेषां वर्तते। देहेन्द्रियमनसां घटपटादीनां च आत्मभिन्नस्य समग्रस्य प्रपञ्चस्य चिद्भास्यत्वं वर्तते। चिद्भास्यत्वम् इति तस्य लक्षणमिति स्वीक्रियताम्। अनात्मा कः? चिद्भास्यः, चिद्भास्यत्वं तस्य लक्षणम्। आत्मा कः? चित्स्वरूपः, चित्त्वं तस्य लक्षणं। तर्हि लक्षणं विलक्षणं वर्तते इति जानीमः। आत्मनः लक्षणं ज्ञातम्, अनात्मनः लक्षणं ज्ञातं, किन्तु लक्षणं ज्ञातं लक्षणपुरस्सरं भेदो ज्ञातः इत्येतावता पर्याप्तं न। यतोहि प्रतिभासतः वैलक्षण्यं न गृहीतं वर्तते। यद्यपि शरीरम् आत्मा न इति ज्ञायते, मनः आत्मा न इति ज्ञायते, तथापि कीदृशः व्यवहारः अस्माकम्? अहं स्थूलः, अहं कृशः, मम किम्, अहं गच्छामि, अहं बुभुक्षितोऽस्मि इत्यादि व्यवहाराः वर्तन्ते न वा? तर्हि यद्यपि लक्षणं पुरस्कृत्य भेदः अस्माभिः ज्ञायते, किन्तु अहं मनुष्यः इत्यादि प्रतिभासः दृश्यतां कीदृशो वर्तते? तर्हि प्रतिभासतः विवेको नास्ति अस्माकं। पश्यन्तु, अहं मनुष्यः इति ज्ञानस्य विरोधि ज्ञानं कीदृशं भवेत्? आत्मा मनुष्यो न, मनुष्यत्वं शरीरस्य धर्मः, आत्मा मनुष्यो न इति ज्ञात्वा प्रयोजनं नास्ति। अहं मनुष्यो न इति ज्ञानं भवेत्, तदस्माकमस्ति वा? नास्ति। प्रतिभासतः अविवेको वर्तते। लक्षणं पुरस्कृत्य भेदः ज्ञायते चेदपि प्रतिभासतः विवेको नास्ति। अतएव देहेन्द्रियमनसाम् आत्मनि आरोपो वर्तते, देहेन्द्रियादिधर्माणामपि आत्मनि आरोपो वर्तते। अतः यद्यपि स्वरूपतः स्वभावतः आत्मनि दुःखं नास्ति, तथापि अध्यासवशात् आत्मनि दुःखित्वाभिमानो वर्तते। अहं दुःखी इत्यादि व्यवहारः क्रियते।
सः व्यवहारः वारणीयः चेत् शास्त्रीयेण ब्रह्मात्मैक्यज्ञानम् अपि ज्ञानेन एव सः वारयितुं शक्यते। शास्त्रीयं तत्त्वमस्यादि महावाक्यजन्यं यत् ब्रह्मात्मैक्यज्ञानं तेन ज्ञानेन एव समूलस्य एतादृशस्य व्यवहारस्य अज्ञानसहितस्य एतादृशस्य व्यवहारस्य निवृत्तिर्भवितुम् अर्हति। यद्यपि लक्षणतः भेदः अस्माभिः ज्ञायते तथापि प्रतिभासतः विवेको न वर्तते, अविवेको वर्तते। अतः शुद्धेपि आत्मनि दुःखित्वाद्यभिमानो वर्तते। अत एव आत्मा संसरति। अयं संसारः वारणीयः चेत् तन्मूलम् अज्ञानं वारणीयं। तच्च कथम् इत्युक्ते तदर्थं शास्त्रीयः पन्थाः एव अनुसरणीयः। तत्त्वमस्यादि महावाक्यजन्य अखण्डाकार अन्तःकरणवृत्त्यवच्छिन्न चैतन्यरूपं ब्रह्मज्ञानं तदर्थमपेक्षितं। तच्च शास्त्राधीनम् इति कृत्वा शास्त्रम् इदम् आरम्भणीयम् इति सिद्धान्तिनाम् अभिप्रायो वर्तते। पश्यन्तु, चिद्भास्यत्वेन लक्षणेन इदङ्कारास्पदानामपि देहेन्द्रियमनसां प्रतिभासतः अहङ्कारास्पदत्वेन तदविवेकात् तेन च शुद्धेऽपि आत्मनि दुःखित्वाद्यभिमानात् शास्त्रीयेण च ब्रह्मात्मैक्यज्ञानेन समूलस्य तस्य निवृत्तेः। तर्हि किम् अज्ञातज्ञापकत्वं वर्तते। अस्माभिः प्रतिभासतः भेदो न गृहीतो वर्तते। लक्षणतः शरीरात्मनोः भेदः गृहीतः चेदपि प्रतिभासतः भेदो न गृहीतः। तर्हि सः भेदः, अगृहीतः यः भेदः, सः ज्ञाप्यते अनेन शास्त्रेण इति कृत्वा इदं शास्त्रम् अज्ञातज्ञापकं वर्तते। अस्य शास्त्रस्य अज्ञातज्ञापकत्वं वर्तते, सप्रयोजनत्वं च वर्तते। इदानीम् आत्मज्ञानं वर्तते किन्तु मोक्षः नास्ति इति उक्तं किल, तस्य किमुत्तरम्? इदानीम् आत्मज्ञानम् अस्माकं यद् वर्तते तत् औपनिषदम् आत्मज्ञानं न वर्तते। अनात्मभ्यः विवेकेन आत्मज्ञानं नास्ति अस्माकं, प्रतिभासतः अविवेकः एव वर्तते। शास्त्रीयेण ज्ञानेन तस्य अविवेकस्य निवृत्तिः कर्तव्या, तदानीमेव मोक्षाख्यं प्रयोजनं सिद्ध्यति। तथा च किं जातं? तस्मात् अज्ञातज्ञापकत्वात् सप्रयोजनत्वाच्च आत्मतत्त्वप्रतिपादनं न व्यर्थम् इदं शास्त्रम् अवश्यम् आरम्भणीयं वर्तते इति शास्त्रारम्भणीयत्वसमर्थनम् इति प्रथमः विचारः। अद्य अस्माभिः मङ्गलश्लोकस्य अर्थः प्रथमघट्टश्च दृष्टो वर्तते। किञ्चित् मन्दवेगेन मया पाठितम् इति अहं मन्ये। श्वः ईषद्वेगः अधिकः भवितुम् अर्हति। श्रीशङ्कराचार्यनवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्रश्रवणालसानां बोधाय कुर्वे कमपि प्रयत्नम्। श्रीगुरुभ्यो नमः। श्वः पुनः मिलामः।